या माया मधुकैटभप्रमथनी या महिषासुरन्मूलिनी या धूम्रेक्षणचण्डमुण्डमैहनी या रक्तबीजनाशिनी शक्तिशुम्भनिशुम्भदैत्यदलिनी या सिद्धिलक्ष्मीः परा सा चण्डी नवकोटिमूर्तिसहिता मां पातु विश्वेश्वरी। स्तुता सुरैर्पूर्वमभीष्टसंश्रयात्तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुश्वरी शुभानि भद्राण्यपि हन्तु चापदः। या साम्प्रतै चौद्धतदैत्यतापितैरस्माभिरीशा च सुरैर्नमस्यते करोतु सा नः शुभहेतुश्वरी शुभानि भद्राण्यपि हन्तु चापदः। या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः करोतु सा नः शुभहेतुश्वरी शुभानि भद्राण्यपि हन्तु चापदः। सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरिविनाशनम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणी नमोऽस्तु ते। शरणागतदीनार्तपरित्राणापरायणे सर्वस्यार्तिहरे देवी नारायणी नमोऽस्तु ते। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोऽस्तु ते।